इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्तः सेमवालः। आदौ मुख्यवार्ताः। प्रधानमन्त्री ब्रूते यत् भारतं प्रत्येकमपि आतंकवादिनां तेषां समर्थकानां चाभिज्ञानपूर्वकं तान् दण्डयिष्यति। प्रधानमन्त्रिणा बिहारे बहुमूल्यपराः भूरि आधारिक संरचना परियोजनाः शिलान्यासपूर्वकं समुद्घाटिताः। भारतेन पहलगाम आतंकवाद्याक्रमणस्य मध्येदृशं पाकिस्तान नागरिकेभ्यः वीजा सेवायाः तत्कालप्रभावेण निलम्बनस्य कृतः निर्णयः। गृहमन्त्री अमितशाहः विदेशमन्त्री डॉक्टर एस जयशंकरः च राष्ट्रपतिं द्रौपदी मुर्मुवर्यां मिलितवन्तौ। भारतेन पाकिस्तानस्य शीर्ष राजनयिकाः समाकारिताः, तेषां सैन्य राजनयिकेभ्यः अवाञ्छितजनस्य सूचना समर्पिता। अपि च आईपीएल क्रिकेट स्पर्धायां रॉयल चैलेंजर्स बेंगलुरू दलस्य सामुख्यम् अद्य सायं एम चिन्नास्वामी स्टेडियम प्रांगणे राजस्थान रॉयल्स दलेन समं भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रावोचत् यत् भारतं बिहारे अवैधरूपेण निवसतां जनानाम् अभिज्ञानं करिष्यति। तेषाम् अभिज्ञानानन्तरं तान् तेषामेव मूलगृहेषु प्रेषयिष्यति। श्रीमोदिना भणितं यत् भारतं आतंकवादिनः तेषां समर्थकान् च नूनमेव दण्डयिष्यति। अनेन प्रोदितं यत् भारतं एतादृशान् अवैधजनान् धरायाः अन्तिमपरिधिं यावत् निवर्तयिष्यति। प्रधानमन्त्री न्यगदत् यत् आतंकवादः नैव सहिष्यते। असौ प्रत्यपादयत् यत् न्यायं सुनिश्चेतुं सर्वसम्भव प्रयासाः करिष्यन्ते। निखिलोऽपि देशः अस्मिन् सत्सङ्कल्पे दृढः अस्ति। प्रधानमन्त्रिणा एतत्सर्वं राष्ट्रिय पञ्चायती राज दिवसस्य अवसरे बिहार मधुबनी जनपदे एकां जनसभां सम्बोधयन् प्रोक्तम्। Friends, today from the soil of Bihar, I say to the whole world, India will identify, track and punish every terrorist and their backers. We will pursue them to the ends of the earth. India's spirit will never be broken by terrorism. Terrorism will not go unpunished. Every effort will be made to ensure that justice is done. The entire nation is firm in this resolve. Everyone who believes in humanity is with us. I thank the people of various countries and their leaders who have stood with us in this time. प्रधानमन्त्री अग्रे अवदत् यत् आतंकवादस्य आक्रमणैः देशस्य आत्मा कदापि खण्डितः नैव भविष्यति। ये हमला सिर्फ निहत्थे पर्यटकों पर नहीं हुआ है। देश के दुश्मनों ने भारत की आत्मा पर हमला करने का दुस्साहस किया। मैं बहुत स्पष्ट शब्दों में कहना चाहता हूं, जिन्होंने ये हमला किया है उन आतंकियों को और इस हमले की साजिश रचने वालों को उनकी कल्पना से भी बड़ी सजा मिलेगी। सजा मिलकर के रहेगी। अब आतंकियों की बची खुची जमीन को भी मिट्टी में मिलाने का समय आ गया है। प्रधानमन्त्रिणा अस्मिन् विषये बलं प्रदत्तं यत् मानवतायां विश्वासरताः समेऽपि जनाः भारतेन साकं सन्ति। अमुना प्रोक्तं यत् अनया घटनया समस्तोऽपि देशः दुःखी व्यथितश्च वर्तते, अथ च पीडित परिवारेण साकं स्कन्धेन स्कन्धं संयोज्य तिष्ठति। इस आतंकी हमले में किसी ने अपना बेटा खोया, किसी ने अपना भाई खोया, किसी ने अपना जीवन साथी खोया। उनमें से कोई बांग्ला बोलता था, कोई कन्नड़ा बोलता था, कोई मराठी था, कोई ओडिया था, कोई गुजराती था, कोई यहाँ बिहार का लाल था। आज उन सभी की मृत्यु पर करगिल से कन्याकुमारी तक हमारा दुख एक जैसा है, हमारा आक्रोश एक जैसा है। स्वीय संबोधनात् पूर्वं प्रधानमन्त्रिणा पहलगाम आतंकवाद्याक्रमणे पञ्चतां प्रापितेभ्यः श्रद्धाञ्जलि प्रदानार्थं 1 मिनिट पर्यन्तं मौनमपि धृतम्। प्रधानमन्त्रिणा बिहार यात्रायाः अवसरे 80,413 कोटि रूप्यकतोऽपि अधिकमूल्यानाम् अनेक विकास परियोजनानां शिलान्यासपूर्वकम् उद्घाटनं कृत्वा राष्ट्राय समर्पणं कृतम्।
अद्य यासां परियोजनानाम् उद्घाटनपूर्वकं कार्यं प्रारब्धं। तेषु गोपालगंजे LPG बॉटलिंग प्लांट योजना, विद्युतीकरण परियोजना, आवास योजनाः, रेल अवसंरचनाः, मार्ग विकास योजनाश्च सम्मिलिताः सन्ति। प्रधानमन्त्री मोदी बिहार यात्रावसरे 77 कोटि रूप्यकाणां रेल परियोजनानाम् उद्घाटनं कृतम्। अथ च 4 रेलयानेभ्यः हरितध्वज प्रदर्शनमपि कृतम्। अमुना मधुबनी जनपदे राष्ट्रिय पंचायती राज दिवसस्य अवसरे आयोजिते एकस्मिन् कार्यक्रमे वीडियो कॉन्फ्रेंसिंग इति माध्यमेन जयनगर पटना नगरयोः मध्ये नमो भारत रैपिड रेलयानं सहरसा लोकमान्य तिलक टर्मिनस्तः मुम्बई नगरं यावत् अमृत भारत एक्सप्रेस रेलयानं च प्रचालयितुं हरितध्वजः प्रदर्शितः। एतद् देशस्य द्वितीयं नमो भारतं रेलयानमस्ति। एतदतिरिच्य चलच्चित्रमन्त्री अपि यात्रिवाही रेलयानद्वयाय हरितध्वजं प्रादर्शयत्। एकं रेलयानं सहरसातः पिपरा पर्यन्तम्, अपरं च समस्तीपुरतः सहरसा पर्यन्तम्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। पहलगाम जनपदे आतंकिभिः कृतमाक्रमणं विरुध्य भारत सर्वकारेण पाकिस्तानस्य नागरिकाणाम् आव्रजनानुमतिपत्रकं निरस्तम्। आव्रजनानुमतिपत्रकं विरुध्य एतत् निरस्तीकरणम् अस्य मासस्य 27 दिनाङ्कात् प्रभावम् आगमिष्यति। गृहमन्त्री अमितशाहः, विदेशमन्त्री डॉक्टर एस जयशंकर च अद्य अपराह्ने राष्ट्रपतिभवने राष्ट्रपति द्रौपदी मुर्मू वर्यया साकं सम्भाषणम् आचरितवन्तौ। एतत् सम्भाषणं पहलगाम आतंक्याक्रमणे पाकिस्तानं विरुध्य भारतस्य कठोर कूटनीतिक पादक्षेपस्य उत्थापनानन्तरम् आचरितमस्ति। अत्रान्तरे विदेशमन्त्रालयेन अद्य दिल्ल्याः साउथ ब्लॉक मध्ये पहलगाम आतंक्याक्रमणस्य विषये कतिपय सुनिश्चित देशानां राजदूतेभ्यः सूचना प्रदत्ता अस्ति। ध्येयमस्ति यत् भारतेन जर्मनी, जापान, पोलैंड, ब्रिटेन, रूस समेतानां नैकेषां देशानां राजदूतेभ्यः आतंक्याक्रमणस्य विषये सूचनाः प्रदत्ताः। भारतं पाकिस्तानस्य शीर्ष राजनयिकाय साद अहमद वारेच इत्यस्मै समनपत्रं प्रदाय तस्य सैन्य राजनयिकेभ्यः नॉन ग्रेटा नोट इति असत्करणीया वाञ्छनीय व्यक्तिविषयिणीं सूचनां प्रायच्छत्। प्राप्तसूत्रानुसारं शीर्ष राजनयिकः ह्यः रात्रौ समाहूतः आसीत्। भारतेन सिन्धु जलसन्धेः निलम्बनम्, अटारी इति सीमाप्रवेशद्वारस्य च पिधानं कृतं। सहैव भारतेन इस्लामाबाद इत्यनेन सह राजनयिकसम्बन्धाः अपि अपचिताः। पाकिस्तानं विरुध्य कठोर कार्याचरणं कुर्वता भारतेन सार्क वीजा इत्यस्याः अपि निलम्बनं कृतमस्ति। पहलगाम आतंक्याक्रमणं निध्याय सर्वकारेण समाकारितं सर्वदलीयोपवेशनं नवदिल्ल्यां सद्य एव समारप्स्यते। उपवेशनम् इदं संसदभवन परिसरे आयोज्यते। गृहमन्त्री अमितशाहः, विदेशमन्त्री डॉक्टर एस जयशंकरः, भाजपा अध्यक्षः JP नड्डा, DMK दलस्य तिरुचि शिवा, NCP दलनेता प्रफुल्ल पटेलः, NCP SP दलनेत्री सुप्रिया सुले, आम आदमी पार्टीति दलस्य संजय सिंह समेताः नैके नेतारः उपवेशनार्थं परिसरे सम्प्राप्ताः सन्ति। भाजपेति दलस्य नेतारः कार्यकर्तारश्च अद्य नवदिल्ल्यां पाकिस्तानोच्चायोगस्य बहिः पहलगामे आतंकिभिः कृतम् आक्रमणं विरुध्य विरोध प्रदर्शनं कृतवन्तः। भाजपा दलस्य विधायकः सतीशोपाध्यायः संवाददातृभिः सह जातायां वार्तायाम् अकथयत् यत् अनया आतंकि घटनया देशस्य नागरिकाणां हृदयानि आक्रोशभरितानि सन्ति। सः प्रोक्तवान् यत् सर्वकारः, देशस्य सेना च पाकिस्तानाय मुखभञ्जनकरं प्रत्युत्तरं दास्यतः। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः अद्य जम्मूकश्मीरस्य पहलगाम जनपदे आतंकिभिः कृतेन प्रहारेण हुतिङ्गतस्य शुभम द्विवेदी इत्यस्य आवासम् अगच्छत्। कानपुरे तस्य अन्तिमसंस्कारात् पूर्वं तस्मै पुष्पाञ्जलिं च प्रायच्छत्। IPL इति 20-20 क्रिकेट स्पर्धा मालिकायाम् अद्य रॉयल चैलेंजर्स बेंगलुरु दलस्य स्पर्धा राजस्थान रॉयल्स दलेन साकं M चिन्नास्वामी स्टेडियम इत्याख्ये क्रीडाङ्गणे सायं 7:30 भविष्यति। यः मुम्बई इंडियंस दलेन हैदराबादे सनराइजर्स हैदराबाद दलं 7 क्रीडकैः पराभूतम् आसीत्। इति वार्ताः।